अथ देव्या कवचम्। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तस्मै ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गः प्रकीर्तिता। उक्तान्यतानि नामानि ब्रह्मणेव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्तः शरणं गता। न तेषां जायते किञ्चिन् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्ष्यसे तान्न संशय। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहिना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता। इत्येथा मातरः सर्वा सर्वयोगसमन्विता नानाभरणसौभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मूसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनि। प्राच्यां रक्षतु मामेन्द्री आग्नेया अग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेन् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेन् धस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेन् चामुण्डा सबवाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेन् धूमामूर्धिं व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेन् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयो द्वारवासिनी। कपोलो कालिका रक्षेन् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेन् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी। स्कन्दयो खड्गनी रक्षेन् बाहु मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेन् अम्बिका चाङ्गुलीषु च। नखाञ्जूलेश्वरी रक्षेन् कुक्षो रक्षेत् कुलेश्वरी। स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेन् गुह्यं गुह्येश्वरी तथा। पूतना कामिका मेढुं गुधे महिषवाहिनी। कट्यां भगवती रक्षेन् जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेन् सर्वकामप्रदायिनी। गुल्फयो नारसिंही च पादपृष्ठे तु तेजसी। पादाङ्गुलीषु श्रीरक्षेन् पादाधस्तलवासिनी। नखान्दृष्टाङ्कराली च केशाश्चैवोर्धकेशिनी। रोमकूपेषु कौवेरी त्वचं वागीश्वरी तथा। रक्तमज्जावसामांसा अस्ति मेदांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेन् छायां छत्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्षेन् मे धर्मधारिणी। प्राणापानो तथा व्याना उदानं च समानकं। वज्रहस्ता च मे रक्षेन् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी। यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेन् पशुं मे रक्ष चण्डिके। पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी। पन्थानं सुपथा रक्षेन् मार्गं सेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यस्तानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मना। कवचेनाव्रतो नित्यं यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभाश्च विजय सर्वकामिका। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं। परमैश्वर्यम् अतुलं प्राप्स्यति भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्यः कवचं देवानामपि दुर्लभं। यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेत् वर्षशतं साग्रम् अपमृत्यो विवर्जितः। नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः। स्थावरं जङ्घं चैव कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। गोचरा खेचराश्चैव जलजाश्चोपदेशिका। सहजा कुलजा माला डाकिनी साकिनी तथा। अन्तरिक्षचरा घोरा डाकिनश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा। ब्रह्मा राक्षसवेतालः कूष्माण्डा भैरवादय। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। मान्नोन्नति भवेद्राज्ञस्तेजो वृद्धिकरं परं। यशसा वर्धते सोऽपि कीर्तिमण्डलभूतले। जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। यावद् भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठति मेदन्यां सन्ततिः पुत्रपौत्रिकी। देहान्ते परं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तस्मै ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गः प्रकीर्तिता। उक्तान्यतानि नामानि ब्रह्मणेव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्तः शरणं गता। न तेषां जायते किञ्चिन् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्ष्यसे तान्न संशय। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहिना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता। इत्येथा मातरः सर्वा सर्वयोगसमन्विता नानाभरणसौभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मूसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनि। प्राच्यां रक्षतु मामेन्द्री आग्नेया अग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेन् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेन् धस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेन् चामुण्डा सबवाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेन् धूमामूर्धिं व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेन् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयो द्वारवासिनी। कपोलो कालिका रक्ष्येन् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेन् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी। स्कन्दयो खड्गनी रक्षेन् बाहु मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेन् अम्बिका चाङ्गुलीषु च। नखाञ्जूलेश्वरी रक्षेन् कुक्षो रक्षेत् कुलेश्वरी। स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेन् गुह्यं गुह्येश्वरी तथा। पूतना कामिका मेढुं गुधे महिषवाहिनी। कट्यां भगवती रक्षेन् जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेन् सर्वकामप्रदायिनी। गुल्फयो नारसिंही च पादपृष्ठे तु तेजसी। पादाङ्गुलीषु श्रीरक्षेन् पादाधस्तलवासिनी। नखान्दृष्टाङ्कराली च केशाश्चैवोर्धकेशिनी। रोमकूपेषु कौवेरी त्वचं वागीश्वरी तथा। रक्तमज्जावसामांसा अस्ति मेदांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेन् छायां छत्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्षेन् मे धर्मधारिणी। प्राणापानो तथा व्याना उदानं च समानकं। वज्रहस्ता च मे रक्षेन् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी। यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेन् पशुं मे रक्ष चण्डिके। पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी। पन्थानं सुपथा रक्षेन् मार्गं सेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यस्तानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मना। कवचेनाव्रतो नित्यं यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभाश्च विजय सर्वकामिका। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं। परमैश्वर्यम् अतुलं प्राप्स्यति भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्यः कवचं देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेत् वर्षशतं साग्रम् अपमृत्यो विवर्जितः। नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः। स्थावरं जङ्घं चैव कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। गोचराखेचराश्चैव जलजाश्चोपदेशिका। सहजा कुलजा माला डाकिनी साकिनी तथा अन्तरिक्षचरा घोरा डाकिनश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मा राक्षसवेतालः कूष्माण्डा भैरवादय। नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मान्नोन्नति भवेद्राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डलभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। यावद् भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठति मेदन्यां सन्ततिः पुत्रपौत्रिकी। देहान्ते परं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते।